ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः, नमस्कारः। मन की बात इत्यत्र पुनरेकवारं भवतां समेषां स्वागतम्। नवेम्बर् मासः बहुविध प्रेरणाः आनयत्। कतिपयदिनेभ्यः पूर्वमेव नवेम्बर् मासस्य 26 दिनाङ्के केन्द्रीय सभागारे संविधान दिवसे विशेषकार्यक्रमस्य आयोजनम् अभवत्। वन्दे मातरम् इत्येतस्य गीतस्य सार्धैकशतवर्षाणां सम्पूर्त्यवसरतः आयोज्यमानानां सम्बद्धानां कार्यक्रमाणां भव्यसमारम्भः सञ्जातः। नवेम्बर् मासस्य 25तमे दिनाङ्के अयोध्यानगर्याः राममन्दिरे धर्मध्वजस्य आरोहणं जातम्। तस्मिन्नेव दिने कुरुक्षेत्रस्य ज्योतिसरस्थले पाञ्चजन्यस्मारकस्य लोकार्पणमभवत्। सखायः, कतिपयदिनेभ्यः पूर्वमेव अहं हैदराबाद नगरे विश्वस्य बृहत्तमस्य लीप इंजिन MRO फैसिलिटी इत्यस्य उद्घाटनं कृतवान्। विमानानाम् अनुरक्षण, जीर्णोद्धरण, परिष्करण सम्बद्धे क्षेत्रे भारतेन एषः महत्वपूर्ण पदक्षेपः विहितः अस्ति। गतसप्ताहे मुम्बई नगरे कार्यक्रमस्य समायोजनक्रमे INS माहे इत्याख्यः विशिष्टयुद्धपोतः भारतीय नौसेनायां सम्मिलितः अभवत्। अथ गते एव सप्ताहे स्काई रूट इत्याख्य संस्थायाः इन्फिनिटी कैंपस इत्येतेन भारतस्य अन्तरिक्षगत पारिस्थितिकी तन्त्राय नूतनायामः दर्शितः अस्ति। एतद् भारतस्य नूतनचिन्तनस्य, नवाचारस्य, युवशक्तेश्च प्रतिबिम्बभूतं जातमस्ति। सखायः, कृषिक्षेत्रे अपि देशः महतीमुपलब्धिम् अवाप्तवान् अस्ति। भारतेन 57,300 मिलियन टन परिमित खाद्यानोत्पादनं विधाय ऐतिहासिकः अभिलेखः सृष्टः अस्ति। 57,300 कोटि टन युतः परिमाणः 10 वर्ष पूर्वापेक्षया भारतस्य खाद्यानोत्पादनं 100 मिलियन टन परिमितं वर्धितमस्ति। भारतेन क्रीडा जगति अपि स्वध्वजः उत्तोलितः अस्ति। कतिपयदिनेभ्यः पूर्वमेव भारताय राष्ट्रमण्डल क्रीडा समायोजनस्य आतिथेयत्व निर्वहणमपि उद्घुष्टम्। एताः उपलब्धयः देशस्य देशवासिनामेव सन्ति। अथ देशस्य जनानाम् एतादृशीः उपलब्धीः आदाय उत्सवाचरणस्य, जनानां सामूहिक प्रयत्नानां, साधारण जनस्य समक्षं समानयानस्य च मन की बात इत्येषः कार्यक्रमः उत्तममञ्चः अस्ति। सखायः, यदि मनसि समर्पणं स्यात्, सामूहिक शक्तिमाश्रित्य दलरूपेण कार्यनिष्पादनार्थं विश्वासः भवेत्, पतनमवाप्य पुनरुत्थानार्थं साहसभावश्च स्यात्, तर्हि कठिनतमेषु कार्येषु अपि साफल्यं सुनिश्चितं जायते। तस्य कालस्य कल्पनं कुर्वन्तु यदा नाम उपग्रहः नासीत्, वैश्विकस्थिति प्रणाली न आसीत्, मार्गदर्शन सौविध्यं च नासीत्। तदा अपि अस्माकं नाविकाः बृहन्नौकाभिः सह समुद्रेषु प्रस्थिताः भवन्ति स्म, निर्धारितस्थानानि च प्राप्नुवन्ति स्म। अधुना समुद्रानतिरिच्य विश्वस्य देशाः अन्तरिक्षस्य च अनन्ताम् उच्चतां परिमापयन्तः सन्ति। आह्वानं तत्रापि तदेव अस्ति। तत्र न तु वैश्विक स्थिति प्रणाली अस्ति, न च संचारस्य तथाविधाः व्यवस्थाः एव सन्ति। तर्हि वयं कथं प्रगतिं प्राप्स्यामः? सखायः, कतिपयदिनेभ्यः पूर्वं सामाजिकान्तर्जालमाध्यमेषु एकं लघुदृश्याङ्कनं मम ध्यानम् आकृष्टवत्। इदं लघुदृश्याङ्कनं इसरो इत्याख्य संघटनेन आयोजितया अद्वितीयया ड्रोन प्रतियोगितया सम्बद्धमासीत्। एतस्मिन् लघुदृश्याङ्कने अस्माकं देशस्य युवानः, विशेषतः अस्माकं जेन् ज़ी इत्याख्यः नूतनवंशक्रमः मंगलग्रह सदृश परिस्थित्यां ड्रोन इत्यस्य उड्डयनपरं प्रयासं करोति स्म। ड्रोन्स् इत्येतानि उड्डीयन्ते स्म, कतिपयानि क्षणानि यावत् सन्तुलितानि भवन्ति स्म, ततः सहसा एव भूमौ पतन्ति स्म। किमर्थं भवन्तः जानाति वा? यतः तत्र उड्डीयमानेषु ड्रोन इत्येतेषु वैश्विकस्थितिप्रणालीगतस्य समर्थनस्य अभावः आसीत्। मंगलग्रहे वैश्विकस्थितिप्रणाली न सम्भवति, अतः ड्रोन्स् इत्येतानि बाह्यसङ्केतान्, मार्गदर्शनं वा न प्राप्तुं शक्नुवन्ति। ड्रोन्स् इत्येतैः स्वछायाग्राहकयन्त्रस्य अथ स्वान्तरनिर्मिततन्त्रस्य च साहाय्येन उड्डयनीयमासीत्। तेन लघ्वाकारकेण ड्रोन इत्येतेन भूस्तरः ज्ञातव्यः आसीत्।
ऊर्ध्वतामापनं विधेयमासीत्। बाधाः अवगमनीयाः आसन्। स्वयमेव सुरक्षितावरोहणमार्गः अन्वेषणीयश्च आसीत्। अत एव ड्रोन्स् इत्येतानि एकैकशः अधः पतितानि जायन्ते स्म। सखायः एतस्यां प्रतियोगितायां पुणे नगरस्य युवकानां दलेन कथञ्चित् सफलता प्राप्ता। तस्य दलस्य अपि ड्रोन् इति बहुवारं पतित्वा दुर्घटितं, परन्तु ते न पराजयं स्वीकृतवन्तः। अनेक प्रयासानाम् अनन्तरम् एतस्य दलस्य ड्रोन् इति मङ्गलग्रहस्य परिस्थित्यां किञ्चित् कालं यावत् उड्डयने समर्थमभवत्। सखायः एतत् लघुदृश्याङ्कनं पश्यतः मम मनसि अन्यत् दृश्यं चित्रितं जातम्। तद्दिनं यदा द्वितीयचन्द्रयानं सम्पर्कात् बहिर्भूतं जातमासीत्, तस्मिन् दिने सम्पूर्णः देशः, विशेषतः वैज्ञानिकाः, क्षणं यावत् नैराश्ययुताः जाताः आसन्। परन्तु सखायः असफलता तान् न अवरुद्धवती। तस्मिन्नेव दिने ते तृतीयचन्द्रयानस्य सफलता कथा लेखनमारब्धवन्तः। अतएव यदा तृतीयचन्द्रयानं सफलतया अवातरत्, तदा केवलम् अभियानमात्रस्य एव सफलता एषा नासीत्। सा तु असफलताम् अतिक्राम्य निर्मितस्य आत्मविश्वासस्य सफलता एव आसीत्। एतस्मिन् लघुदृश्याङ्कने ये युवानः दृश्यमानाः सन्ति, तेषां नेत्रेषु अपि अहं तादृशा एव कान्तिम् अपश्यम्। सर्वदैव नाम अस्माकं युवजनानां समर्पणम्, अस्माकं वैज्ञानिकानां प्रतिबद्धतां च यदापि पश्यामि, तदा मम हृदयम् उत्साहेन पूरितं जायते। युवजनानां समर्पणम् एतत् विकसितभारतस्य महत्तमं बलमस्ति। मम प्रियाः देशवासिनः, भवन्तः सर्वे मधुनः माधुर्येण अवश्यमेव परिचिताः भवेयुः। परं वयम् एतत् न जानीमः यत् एतस्य पृष्ठे कतिपयजनानां श्रमः भवति, कतिपयपरम्पराः भवन्ति, अथ च प्रकृत्या सह कीदृशः सम्बन्धः भवति इति। सखायः जम्मू कश्मीर प्रदेशे पर्वतीय क्षेत्रेषु सुलाई इति वन्य तुलसी पादपस्य पुष्पैः एतस्य स्थलस्य मधुमक्षिकाः उत्कृष्ट मधुनः निर्माणं कुर्वन्ति। एतस्य मधुनः वर्णः श्वेतः भवति, यद्धि रामबन सुलाई हनी इत्येतेन नाम्ना प्रोच्यते। कतिपय वर्षेभ्यः पूर्वं रामबन सुलाई हनी इत्येतस्मै मधुने GI टैग इति मानकं प्रदत्तम्। ततः एतस्य मधुनः प्रचलनम् अभिज्ञानं वा सकले देशे जायमानमस्ति। सखायः दक्षिणकन्नडजनपदस्य पुत्तूरक्षेत्रे मधुत्पादनाय तत्रत्याः वनस्पतयः उत्कृष्टाः मन्यन्ते। अत्र ग्रामजन्य इति नाम्नी कृषकसंस्था एतस्मै प्राकृतिकोपहाराय नूतन दिशां प्रददाति। ग्रामजन्य इति संस्था अत्र प्रोसेसिंग यूनिट इत्यस्य आधुनिक घटकस्य निर्माणमकरोत्, यत्र प्रयोगशाला संग्रहण वितरण ज्ञापन सदृशानि सौविध्यानि अपि योजितानि। साम्प्रतम् एतत् मधु ब्रांडेड इति विशिष्टाभिज्ञानं धृत्वा ग्रामेभ्यः नगरेषु समागच्छति। एतस्य प्रयासस्य लाभं 500,200 संख्याकाः कृषकाः प्राप्नुवन्ति। सखायः कर्णाटकस्य तुमकुरु जनपदे शिवगंगा कालंजिया इति नाम्न्याः संस्थायाः प्रयासः अपि प्रशस्यः अस्ति। एतया संस्थया प्रत्येक सदस्याय आरम्भे मधुमक्षिका पेटिकाद्वयं प्रदीयते। एतेन पदक्षेपेण एषा संस्था अनेक कृषकान् स्वप्रकल्पेन सह संयोजितवती। साम्प्रतम् एतया संस्थया सह सम्बद्धाः कृषकाः मिलित्वा मधुनः संग्रहणं कुर्वन्ति। पैकेजिंग इति श्रेष्ठ वितरण प्रक्रियया उत्पादान् स्थानीय विपणि केन्द्रेषु प्रेषयन्ति। एतेन लक्षाधिकरूप्यकात्मक धनोपार्जनमपि एते कुर्वन्तः सन्ति। एतादृशमेव उदाहरणं नागालैंड राज्यस्य क्लिफ हनी हंटिंग इत्यस्य अस्ति। नागालैंड राज्यस्य चोकलांगन ग्रामे खियामनी यांगन इति जनजातीयः शताब्दिभ्यः मधुनः संग्रहणस्य कार्यं कुर्वन्ति। अत्र मधुमक्षिकाः वृक्षेषु न अपितु उच्चशिलासु स्वगृहाणां निर्माणं कुर्वन्ति। अतः मधुनः संग्रहणस्य कार्यमपि बहु संकटयुक्तं भवति। अत्रत्याः जनाः मधुमक्षिकाभिः सह मृदुभाषणं कुर्वन्ति, ताभ्यः अनुमतिं प्राप्नुवन्ति। जनाः ताः सूचयन्ति यदद्यते मधुसंग्रहणार्थम् आगताः, तदनन्तरं मधुनः संग्रहणं ते कुर्वन्ति।
सखायः साम्प्रतं भारतं मधुत्पादनस्य क्षेत्रे नूतनोपलब्धीः प्राप्नोति। 11 वर्षेभ्यः पूर्वं देशे मधुत्पादनं 670,000 मीट्रिक टन परिमितमासीत्। साम्प्रतमेतद् वर्धित्वा 1.5 लाख मीट्रिक टन परिमितेः अपि अधिकं सञ्जातम्। विगत कतिपय वर्षेषु मधुनः निर्यातक्रमः अपि त्रिगुणाधिकः अभवत्। हनी मिशन इति कार्यक्रमस्य अन्तर्गतं खादी ग्रामोद्योगः जनेषु 2 लाखतः अपि अधिकानां मधुमक्षिका पेटिकानां वितरणं कृतवान्। एतेन सहस्राधिकाः जनाः वृत्तेः नूतनावसरान् प्राप्तवन्तः। अर्थात् देशस्य भिन्नक्षेत्रेषु मधुनः माधुर्यमपि वर्धमानमस्ति। एतेन माधुर्येण कृषकाणाम् आयः अपि वर्धमानः। मम प्रिय देशवासिनः, हरियाणा राज्यस्य कुरुक्षेत्रे महाभारतस्य युद्धम् अभवत्, एतद् वयं जानीमः। परं साम्प्रतं भवन्तः तत्र महाभारतानुभव केन्द्रे साक्षात् युद्धस्य एतस्य अनुभूतिं कर्तुं शक्नुवन्ति। एतस्मिन् अनुभव केन्द्रे महाभारतस्य गाथा 3D लाइट एंड साउंड शो, डिजिटल टेक्निक इत्यादि प्रविधिभिः सह प्रदर्श्यते। नवेम्बर् मासस्य 25 तिथौ यदाहं कुरुक्षेत्रं गतवान् आसम्, तदा अनुभव केन्द्रस्य अनुभवेन अहम् आनन्देन परिपूरितः आसम्। सखायः कुरुक्षेत्रे ब्रह्म सरोवरे आयोजिते अन्ताराष्ट्रिय गीता महोत्सवे सहभागः अपि मत्कृते अतिविशिष्टः आसीत्। अहम् एतद् दृष्ट्वा अत्यधिक प्रभावितः अभवन् यत् कथं विश्वस्य जनाः दिव्यग्रन्थ गीतया प्रेरिताः भवन्ति। एतस्मिन् महोत्सवे यूरोप मध्यैशिया क्षेत्रे समेत्य विश्वस्य अनेक देशानां सहभागः अस्ति। एतस्य मासस्य आरम्भे सऊदी अरेबिया इत्येतस्मिन् देशे प्रथमवारं कस्मिंश्चिदपि सार्वजनिकमञ्चे गीतायाः प्रस्तुतिः सञ्जाता। यूरोप महाद्वीपस्य लाट्विया देशे अपि स्मरणीयस्य एकस्य गीता महोत्सवस्य आयोजनम् अभवत्। एतस्मिन् महोत्सवे लाट्विया, एस्टोनिया, लिथुवानिया, अल्जीरिया इत्येतेषां देशानां कलाकाराः उत्साहेन सहभागं कृतवन्तः। सखायः भारतस्य महत्यां संस्कृतौ शान्तेः करुणायाश्च भावः सर्वदा मूर्ध्नि अवर्तत। भवन्तः द्वितीय विश्वयुद्धकालं स्मरन्तु, यदा सर्वत्र भयावहा वैनाशिकी स्थितिः प्रसृता आसीत्। एतादृशे कठिने काले गुजरात राज्यस्य नवानगरस्य जाम साहब इत्येवं प्रकीर्तितेन महाराजेन दिग्विजय सिंहेन यद्धि महत् कार्यं कृतं तदद्यापि अस्मभ्यं प्रेरणादायकमस्ति। तदा जाम साहब वर्यः कस्यापि सामरिक संघटन विषये, युद्ध रणनीति विषये वा नैव चिन्त्यमानः आसीत्, अपितु तस्य चिन्ता इयमासीत् यत् प्रवर्तमानायां विश्वयुद्धस्थितौ पोलेण्ड देशवासिनः यहूदी बालान् कथं रक्षयेयम्। तदा गुजरात राज्ये सहस्रशः बालान् संरक्ष्य तेभ्यः नवजीवनं प्रदत्तवान् असौ अधुनापि उदाहरणभूतः अस्ति। कतिपय दिनेभ्यः पूर्वमेव इजरायल देशस्य दक्षिणवर्तिनि स्थले मोशाव नेवातिम् इत्यत्र जाम साहब वर्यस्य प्रतिमा अनावृता। एतद्धि तदीयम् अति विशिष्टं सम्माननम् आसीत्। विगत वर्षे पोलेण्ड देशस्य वार्शा इत्यत्र जाम साहब वर्यस्य स्मारके श्रद्धा सुमनार्पणस्य सौभाग्यमहम् आप्तवान्। मत्कृते तत्क्षणम् अविस्मरणीयमेव स्थास्यति। मम प्रियाः देशवासिनः, नातिचिरमेव प्राकृतिक कृषिपरे एकस्मिन् विशाल सम्मेलने सहभागितां कर्तुमहं कोयम्बटूर नगरं गतवान् आसम्। दक्षिण भारते प्राकृतिक कृष्यै जायमानान् प्रयासान् च दृष्ट्वा अहम् अतिप्रभावितः जातः। कियन्त एव योग्याः प्रशिक्षिताश्च युव व्यवसायिनः अधुना प्राकृतिक कृषिक्षेत्रम् अङ्गीकुर्वन्तः सन्ति। अहमपि तत्र कृषकैः सह संवादम् अकर्वम्, तेषां च अनुभवान् अभिज्ञातवान्। प्राकृतिक कृषिः भारतस्य प्राचीन परम्परासु अन्विता अस्ति। अथ अस्माकं सर्वेषामपि कर्तव्यमस्ति यत् पृथ्वी मातुः रक्षायै एतत् क्षेत्रं सन्ततम् अग्रे वर्धापयेम। सखायः, विश्वस्य प्राचीनतमा भाषा अथ च विश्वस्य प्राचीनेषु नगरेषु अन्यतमं नगरम् इत्येतयोः सङ्गमः सर्वदा अद्भुतः भवति। अहं काशी तमिल संगमम् इत्येतस्य चर्चां कुर्वन्नस्मि। डिसेम्बर् मासस्य 2 दिनाङ्कात् काश्याः नमो इत्याख्ये घट्टे चतुर्थक्रमिकः काशी तमिल संगमम् इत्याख्यः कार्यक्रमः समारप्स्यते। ऐषमः काशी तमिल संगमम् इत्येतस्य कार्यक्रमस्य विषयः अतिरोचकः लर्न तमिल करकलम् इत्येषः अस्ति। काशी तमिल संगमम् इत्येतद्धि
सर्वेभ्यः तादृशेभ्यः जनेभ्यः महत्वपूर्ण मञ्चत्वेन संवृत्तमस्ति ये तमिलभाषायां स्निह्यन्ति। काशीवासिभिः सह यदा अपि वार्ता भवति तदा ते सर्वदा विज्ञापयन्ति यत् काशी तमिल संगमम् इत्येतस्मिन् कार्यक्रमे सहभागितां कृत्वा तेषां प्रसन्नता भवति। एतेन माध्यमेन ते नूतनं किमपि अध्येतुम् अथ नूतन जनैः सह मेलितुम् अवसरं प्राप्नुवन्ति। ऐषमः अपि काशीवासिनः पूर्णोत्साहेन तमिलनाडु राज्यतः आगमिष्यमाणानां भ्रातृभगिनीनां स्वागतार्थम् अत्युत्सुकाः सन्ति। सर्वान् प्रति मदीयः आग्रहः एषः यत् भवन्तः काशी तमिल संगमम् इत्यस्य अङ्गभूताः अवश्यं भवन्तु। एतेन सहैव एतत् सदृशानां मञ्चानां विषयेऽपि अवश्यं चिन्तयन्तु यैः एकं भारतं श्रेष्ठं भारतम् इत्येषा हि भावना दृढा जायेत। अत्र पुनरपि वक्तुकामः अहं तमिल संस्कृतिः उत्कृष्टा, तमिल भाषा उत्कृष्टा, तमिल भाषा भारतस्य गौरवम्। मम प्रियाः देशवासिनः, यदा भारतस्य सुरक्षातन्त्रं दृढतामाप्नोति तदा प्रत्येकमपि भारतीयः गर्वान्वितः भवति। विगते सप्ताहे मुम्बै इत्यत्र INS माहे इत्याख्यः योद्धृजलपोतः भारतीय नौसेनायां सम्मिलितः जातः। केषुचित् जनेषु एतस्य जलपोतस्य स्वदेश निर्मित संकल्पनायाः महती चर्चा जायमाना अस्ति। तत्रैव पुडुचेरी मालाबार इत्यनयोः तटवर्तिनः जनास्तु एतस्य नाम्ना एव प्रसन्नाः सन्ति। वस्तुतः माहे इत्येतत् नाम तस्मिन् माहे स्थाने संस्थापितं यस्य प्रसिद्धं समृद्धं च ऐतिहासिकं रिक्थम् अवर्तत। केरल तमिलनाडु राज्ययोः अनेके जनाः एतस्मिन् विषये अवधानं कृतवन्तः स्युः यदेतस्य युद्धपोतस्य प्रतीकचिह्ने कलारिपयट्टु इत्येतस्यां युद्धशैल्यां प्रयुज्यमानम् उरुमि खड्गमिव पारम्परिकं शिथिलखड्गं दृश्यमानमस्ति। एतदस्माकं सर्वेषां कृते गर्वविषयः यत् अस्माकं नौसेना अत्यन्तं तीव्रगत्या आत्मनिर्भरतां दिशि प्रवर्धमानमस्ति। डिसेम्बर मासस्य 4 दिनाङ्के च वयं नौसेना दिवसमपि आचरिष्यामः। एषः हि अस्माकं सैनिकानाम् अदम्य साहसार्थं पराक्रमार्थं च सम्माननं प्रदातुं विशिष्टावसरः भवति। सखायः, ये जनाः नौसेना सम्बद्धे पर्यटने रुचिं सन्धारयन्ति तेभ्यः अस्माकं देशे विभिन्नानि स्थानानि सन्ति यत्र गत्वा ते आत्मानं विशिष्टं शिक्षितुं शक्नुवन्ति। देशस्य पश्चिमवर्तिनि तटे गुजरात राज्यस्य सोमनाथस्य समीपे दीव इत्याख्यः एकः जनपदः अस्ति। दीव इत्यत्र INS खुखरी इत्येतस्मै जलपोताय समर्पितः खुखरी स्मारक संग्रहालयः अस्ति। तत्रैव गोवा राज्ये नौसेना विमान संग्रहालयः अस्ति, यः एशिया द्वीपवर्ती विरलः विशिष्टश्च संग्रहालयः अस्ति। फोर्ट कोच्चि इत्यस्य INS द्रोणाचार्य इत्येतस्मिन् भारतीय सामुद्रिक सेना संग्रहालयः अस्ति, यत्र अस्माकं देशस्य सामुद्रिकम् इतिहासम् अथ भारतीय नौसेनायाः क्रमिकोन्नतिं द्रष्टुं शक्नुमः। श्री विजयपुरं यद्धि पूर्वं पोर्ट ब्लेयर इति नाम्ना कथ्यते स्म, तत्र समुद्रिका इत्याख्यः नौसेना सामुद्रिक संग्रहालयः तस्य क्षेत्रस्य समृद्धेतिहासं समक्षम् आनेतुं प्रसिद्धमस्ति। कारवार इत्यस्य रवीन्द्रनाथ टैगोर तटे वारशिप इति संग्रहालये प्रक्षेपास्त्राणां शस्त्राणां च प्रतिकृतयः स्थापिताः सन्ति। विशाखापत्तनम इत्यत्र अपि एकः जलगतः पोतः, उदग्रयानं विमानसंग्रहालयश्च सन्ति, ये भारतीय नौसेनया सम्बद्धाः सन्ति। अहं भवतः सर्वान् प्रति विशेषरूपेण सैन्येतिहासे रुचिधारकान् जनान् प्रति आग्रहं करोमि यत् भवन्तः एतान् संग्रहालयान् द्रष्टुम् अवश्यं गच्छन्तु। मम प्रियाः देशवासिनः, शीतकालः आगतः अस्ति। एतेन च सह शीतकालिकपर्यटनस्य अपि समयः समारब्धः अस्ति। विश्वस्य अनेकैः देशैः शीतकालिकं पर्यटनं स्वीयायाः अर्थव्यवस्थायाः प्रमुखाधारत्वेन एव समुपकल्पितमस्ति। अनेकेषु देशेषु विश्वस्य सर्वाधिकः सफलः शीतकालिकमहोत्सवः अथ शीतकालिकः क्रीडाप्रारूपगताः उपक्रमाः सन्ति। एतैः देशैः स्कीइंग, स्नोबोर्डिंग, स्नो ट्रेकिंग, आइस क्लाइम्बिंग, फैमिली स्नो पार्क्स इत्येतादृशाः अनुभवाः स्वीयाभिज्ञानरूपाः कृताः। एतैः स्वीयाः शीतकालिकोत्सवाः अपि वैश्विकाकर्षणत्वेन परिवर्तिताः।
सखायः अस्माकं देशे अपि शीतकालिकपर्यटनस्य प्रत्येकं क्षमता उपलब्धा अस्ति। अस्माकं समीपे पर्वताः सन्ति, संस्कृतिरपि अस्ति, अथ साहसिककृत्यार्थम् असीम सम्भावनाः अपि भवन्ति। अहं प्रसन्नः अस्मि एषु दिनेषु उत्तराखण्ड राज्यस्य शीतकालिकपर्यटनक्षेत्रं जनान् अत्यन्तम् आकर्षितान् कुर्वत् अस्ति। शीतर्तौ औली, मुनस्यारी, चोपटा, डेयारा इत्येतादृशानि स्थानानि अत्यन्तं प्रसिद्धानि जायमानानि सन्ति। कतिपय सप्ताहेभ्यः पूर्वं पिथौरागढ़ जनपदे 14,500 फीट इत्येतस्मात् अपि अधिकोन्नते शिखरे आदि कैलाश इत्यत्र राज्यस्य प्रथमः हाई अल्टिट्यूड अल्ट्रा रन मैराथन इति धावनक्रमः आयोजितः आसीत्। एतस्मिन् आयोजने देशस्य 18 राज्येभ्यः 750 संख्याकाः क्रीडालवः सहभागं कृतवन्तः आसन्। 60 किलोमीटर दीर्घस्य आदि कैलास परिक्रमा धावनक्रमस्य प्रारम्भः अत्यन्तं हेममये वातावरणे प्रातः 5 वादने जातमासीत्। एतावति शैत्ये सत्यपि जनेषु महान् उत्साहः दर्शनयोग्यः आसीत्। आदि कैलासस्य यात्रायां 3 वर्षेभ्यः पूर्वं 200 संख्याकेभ्यः अपि न्यूनाः एव पर्यटकाः आयान्ति स्म, परन्तु एषा संख्या अधुना समेध्य 30,000 समजायत। सखायः कतिपयानां सप्ताहानाम् अनन्तरम् उत्तराखण्ड राज्ये शीतकालिक क्रीडानामपि आयोजनं संकल्पितमस्ति। समग्र देशस्य क्रीडकाः, साहसिक क्रिया प्रेमिणः, क्रीडा सम्बद्धाश्च जनाः एतत् आयोजनमालक्ष्य उत्साहिनः सन्ति। स्कीइंग इत्येतद् भवतु, स्नोबोर्डिंग इत्येतद् वा, हिमाच्छादित भूमौ आयोक्ष्यमाणानाम् अनेकासां क्रीडानां सज्जताः समारब्धाः सन्ति। उत्तराखण्ड राज्येन शीतकालिक पर्यटनस्य अभिवृद्ध्यर्थं सम्पर्क क्षेत्रे, संरचना क्षेत्रे चापि अवधानं कृतमस्ति। होमस्टे इति गृहगत विश्रान्ति निलयमालक्ष्य नीतिः अपि निर्मिताः सन्ति। सखायः शीतर्तौ वेड इन इंडिया इत्यस्य विवाहकालस्य अपि विशिष्टः उत्साहः भवति। शीतर्तोः सुवर्णमयः आतपः भवेत्, पर्वतेभ्यः अवतरत् कुहराच्छादकं वा। डेस्टिनेशन वेडिंग इति स्थान विशेषे विवाहार्थं पर्वतक्षेत्रमपि अत्यन्तं प्रसिद्धं जायमानमस्ति। अनेके विवाह संस्काराः एषु दिनेषु गंगातीरे जायमानाः सन्ति। सखायः शीतकालिकेषु एतेषु दिनेषु हिमालय पर्वत शृङ्खलाः एतादृशस्य विशिष्टस्य अनुभवस्य भागभूताः भवन्ति। एष च अनुभवः आजीवनमस्मासु अवतिष्ठते। भवन्तः यदि प्रवर्तमाने शीतर्तौ कुत्रचित् गन्तुं विचारयेयुः तर्हि हिमालय पर्वत शृङ्खलाः अपि विकल्पत्वेन अवश्यं कल्पनीयाः। सखायः कतिपय सप्ताहेभ्यः पूर्वमहं भूटान देशमगच्छम्। एतादृशेषु प्रवासेषु विभिन्न प्रकारकाणां संवादानां चर्चानां च अवसरः आप्यते। मदीयायाम् एतस्यां यात्रायाम् अहं भूटान नरेशं, वर्तमान नरेशस्य पितरं, यः स्वयमपि पुरा नरेशः आसीत्, तत्रत्यं प्रधानमन्त्रिणम्, अन्यजनान् च अमिलम्। एतस्मिन् अवधौ प्रत्येकं मुखादपि एकः विषयः श्रुतः। बुद्धिस्ट रिलिक्स इत्युक्ते भगवतः बुद्धस्य पवित्रावशेष प्रेषणार्थं भारतवासिनः प्रति सर्वेपि आभारं प्रकटयन्तः आसन्। अहं यदा यदा एतत् श्रुतवान् तदा तदा मम हृदयं गर्वान्वितं जातम्। सखायः भगवतः बुद्धस्य पावनावशेषानादाय अन्येषु देशेषु अपि एतादृशः एव उत्साहः दृष्टिं गतः। विगतमासे एव राष्ट्रीय संग्रहालयतः एते पवित्रावशेषाः रशिया देशस्य कलमीकिया इत्यत्र नीताः आसन्, यत्र बौद्धधर्मस्य विशेष महत्त्वमस्ति। अहं सूचितः यत् एतेषां दर्शनार्थं रशिया देशे सुदूरवर्ति क्षेत्रेषु निवसन्तः अपि बहवो जनाः तत्र प्राप्तवन्तः। एते पवित्रावशेषाः मंगोलिया, वियतनाम, थाईलैंड देशान् यावदपि समानीताः सन्ति। सर्वत्र महान् उत्साहः एतदर्थं दृष्टिं गतः। एतेषां दर्शनार्थं थाईलैंड देशस्य नृपः अपि प्राप्तः आसीत्। सम्पूर्ण विश्वे भगवतः बुद्धस्य पवित्रावशेषान् प्रति एतादृशीं गाढां सम्पृक्तिमभिज्ञाय मनः आनन्दभावभरितं जायते। एतत् श्रुत्वा अत्यन्तं प्रसन्नता भवति यत् एतादृशः कश्चन प्रकल्पः समग्र विश्वस्य जनान् परस्परं संयोजनक्रमे माध्यमरूपः सञ्जायते।
मम प्रियाः देशवासिनः, अहं सर्वदा भवतः वोकल फॉर लोकल इति मन्त्रं स्वजीवने निवेशयितुं निवेदयामि। साम्प्रतमेव केभ्यश्चित् दिवसेभ्यः पूर्वं सम्पन्ने G20 इति 20 देशानां शिखर सम्मेलने यदा विश्वनेतृभ्यः उपहारदानस्य प्रसङ्गः सञ्जातः तदापि मया पुनः उक्तं वोकल फॉर लोकल इति। यैः उपहारैः अहं देशवासिनां प्रतिनिधिरूपेण विश्वनेतृभ्यः सम्मानं प्रदत्तवान्। तेषु सर्वेषु अस्य भावनायाः सविशेषं विचारः कृतः। G20 सम्मेलनक्रमे मया दक्षिण अफ्रीका देशस्य राष्ट्रपतये नटराज नैमित्तिकी कांस्य प्रतिमा प्रदत्ता, या तञ्जावूरस्य सांस्कृतिक दायेन सम्बद्धायाः चोलकालीन शिल्प परम्परायाः अद्भुतम् उदाहरणम्। केनडा देशस्य प्रधानमन्त्रिणे रजत निर्मिताश्वस्य प्रतिकृतिः दत्ता, या राजस्थानस्य उदयपुरस्य उत्कृष्टां शिल्पकलां प्रदर्शयति। जापान देशीय प्रधानमन्त्रिणे रजत निर्मिता बुद्ध प्रतिकृतिः उपायनीकृता, यत्र तेलंगानायाः करीमन नगरस्य विख्यातस्य रजत शिल्पकर्मणः सूक्ष्मता दृश्यते। इटली देशस्य प्रधानमन्त्रिणे पुष्पाकृति सम्भूषितं रजतमय दर्पणम् उपहारत्वेन प्रदत्तम्। एतदपि करीमनगरस्यैव पारम्परिक धातु शिल्पकलायाः द्योतकः। ऑस्ट्रेलिया प्रधानमन्त्रिणे मया कांस्य घटिता उर्लिः समर्पिता। एतत् केरलस्थ मन्नार प्रदेशस्य उत्कृष्टं कौशलम्। ममोद्देश्यमासीत् यत् जगदितं भारतीयं शिल्पं, भारतीयां कलां, भारतीयां परम्परां च अवगच्छेत्, अस्माकं च शिल्पिनां प्रतिभा वैश्विकमञ्चं प्राप्नुयात्। सखायः, अहं प्रसन्नोऽस्मि यत् वोकल फॉर लोकल इत्यस्य भावनां देशस्य कोटिशः जनाः स्वजीवनस्य अविभाज्याङ्शत्वेन अङ्गीकृतवन्तः। अस्य वर्षस्य उत्सव समये यदा भवन्तः क्रय कर्म कर्तुम् आपणं गतवन्तः, तदा सर्वेपि अवश्यमेव एतत् अनुभूतवन्तः यत् जनानां रुचौ गृहेषु आगच्छत्सु वस्तुषु च एकः स्पष्टः सङ्केतः अदृश्यत। देशः पुनः स्वदेशी वस्तूनि प्रति प्रवर्तते। जनाः स्वेच्छया भारतीयोत्पादान् चिन्वन्ति स्म। एतत् परिवर्तन प्रवाहे लघु आपणिकैरपि अनुभूतः। अस्मिन् वारे युवानः अपि वोकल फॉर लोकल इत्यभियानाय गतिं दत्तवन्तः। आगच्छत्सु केषुचित् दिवसेषु क्रिस्मस् पर्वणि नूतनवर्षे च क्रयकर्म परम्परायाः नूतनः कालः आगन्तास्ति। अतः अहं पुनरपि भवतः स्मारयामि यत् वोकल फॉर लोकल इति मन्त्रम् अवश्यं स्मरन्तु। क्रीणीत तदेव यत् देशे निर्मितं, विक्रीणीत तदेव यस्मिन् देशवासिनां परिश्रमः निहितो भवेत्। मम प्रियाः देशवासिनः, भारतीय क्रीडा क्षेत्रस्य दृष्ट्या अयं मासः अत्यन्तं सफलः अभवत्। याथार्थ्ये सुपर हिट आसीत्। अस्य मासस्य आरम्भः भारतीय महिला दलेन ICC इति अन्ताराष्ट्रिय क्रिकेट परिषदः महिला विश्व चषक विजयेन अभवत्। एतदनन्तरमपि क्रीडाङ्गणे बहूनि क्रीडाकार्य जातानि दृष्टानि। साम्प्रतमेव टोकियो नगरे बधिर ओलिम्पिक्स इत्याख्या अन्ताराष्ट्रिय क्रीडा सम्पन्नास्ति, यत्र भारतदेशेन सार्वकालिकम् उत्कृष्टतमं प्रदर्शनं कृत्वा 20 पदकानि अवाप्तानि। अस्माकं महिला क्रीडिकाभिः अपि कबड्डी विश्व चषकं विजित्य इतिहासः एव निर्मितः। सम्पूर्ण स्पर्धायां ताभिः सर्वोत्कृष्टं प्रदर्श्य प्रत्येकं भारतवासिनां हृदयानि विजितानि। विश्व बॉक्सिंग चषकस्य निर्णायक चक्रेपि क्रीडकानां प्रदर्शनम् अत्युत्तममासीत्, यत्र तैः 20 पदकानि विजितानि। सखायः, यस्मिन् विषये इतोपि अधिकं चर्चा भवति तदस्ति अस्माकं महिला दलस्य अन्ध क्रिकेट विश्व चषकस्य विजयः। अतीव महदद्भुतः विषयोऽस्ति यत् अस्माकं दलेन एकस्यामपि स्पर्धायां पराजयं विना निर्णायकस्पर्धेयं विजितास्ति। एतासां सर्वासां क्रीडकानां प्रति देशवासिनां महत् गौरवम्। मम अनेन दलेन साकं प्रधानमन्त्री निवासे मेलनं जातम्। नूनम् अस्य दलस्य साहसं, धैर्यम्, उत्साहश्च अस्मान् बहु शिक्षयन्ति। एषः विजयः भारतीय क्रीडेतिहासस्य महत्तमेषु जयेषु अन्यतमः, यः प्रत्येकं भारतवासिनम् अनारतं प्रेरयिष्यति। सखायः, अद्यतनकाले अस्माकं देशे एन्ड्यूरेन्स् स्पोर्ट्स् इत्यस्य नूतना क्रीडा संस्कृतिरपि त्वरितगत्या प्रवृत्ता दृश्यते। एन्ड्यूरेन्स् स्पोर्ट्स् इत्यनेन मम अभिप्रायः तादृशेन क्रीडा व्यापारेण वर्तते, यस्मिन् स्वस्य सामर्थ्य सीम्नः परीक्षा भवति। किञ्चित् वर्षपूर्वं यावत् मैराथन
बाइकेथॉन इत्यादयः विशेषकार्यक्रमाः केवलं कतिपयानां विशिष्टजनानामेव परिसीमिताः आसन्, परमधुना तु बहुधा परिवर्तितमस्ति। ज्ञापितोऽस्मि यदशेषे हि देशे प्रतिमासं 15,000 अधिकानि एन्ड्यूरेन्स् स्पोर्ट्स् इत्यस्य आयोजनानि भवन्ति। एतेषु कार्यक्रमेषु भागं ग्रहीतुं क्रीडकाः दूरतोऽपि दूरं गच्छन्ति। सखायः एन्ड्यूरेन्स् स्पोर्ट्स् इत्यस्य एव एकं विशिष्टम् उदाहरणमस्ति आयरनमैन ट्रायथलॉन इति। कल्पनीयं यदि भवद्भ्यः एतदुक्तं स्यात् यत् भवतां पार्श्वे एकस्मात् दिवसादपि न्यूनः कालः वर्तते, अपि च भवद्भिः एतानि 3 कार्याणि करणीयानि। समुद्रे 4 किलोमीटर पर्यन्तं प्लवनम्, 80+ किलोमीटर पर्यन्तं द्विचक्रियान चालनम्, अथ च प्रायः 240 किलोमीटर पर्यन्तं मैराथन धावनम्। तर्हि भवन्तः चिन्तयिष्यन्ति यत् कथमिदं सम्भवम्, किन्तु येषां साहसं धैर्यं च लौहमयं ते एतत् दुष्करं कर्म निर्विघ्नं साफल्येन समापयन्ति। अतएव स्पर्धेयं आयरनमैन ट्रायथलॉन इत्यनेन कथ्यते। गोवा प्रदेशे नातिचिरमेव एतादृशमेव एकम् आयोजनं सम्पादितम्। अद्यतने एतादृशेषु आयोजनेषु बहवः जनाः सोत्साहं भागग्रहणं कुर्वन्ति। एवं विधाः अन्याः नैकाः स्पर्धाः अपि सन्ति याः अस्माकं युवमित्राणां मध्ये अत्यन्तं लोकप्रियाः भवन्ति। साम्प्रतं बहवः जनाः फिट इंडिया संडेज ऑन साइकिल इत्यादि कार्यक्रमेषु सहभागित्वं निर्वोढुम् एकत्र समागच्छन्ति। एते एव सर्वे उपक्रमाः फिटनेस इति स्वास्थ्य संवर्धनाय प्रोत्साहनं जनयन्ति। सखायः, प्रतिमासं भवद्भिः सह मम संवादः मम कृते नूतनानुभवरूपेण भवति। स्वसन्देशेषु भवतां गाथाः प्रयासाश्च मां प्रत्यग्रभावेन प्रेरयन्ति। स्वसन्देशेषु भवन्तः यान् परामर्शान् प्रेषयन्ति, यान् अनुभवान् श्रावयन्ति, तैः अस्मिन् कार्यक्रमे मया भारतस्य वैविध्यं समाहर्तुं तान् समग्रतया ग्रहीतुं प्रेरणा प्राप्यते। यदा वयम् आगामि मासे मिलामः तदा प्रवर्तमानोऽयं संवत्सरः समाप्तेः समीपं भविष्यति। देशस्य बहुषु भागेषु शैत्यं तीक्ष्णं भविष्यति। शैत्यकालस्य अस्मिन् ऋतौ भवन्तः स्वस्य परिवारस्य च सविशेषम् अवधानेन संरक्षणं कुर्वन्तु। आगामि मासे अहं नूतन विषयान्, नूतन व्यक्तित्वान् च अवश्यं चर्चिष्यामि। बहुशः धन्यवादाः। नमस्कारः। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।